श्रीमात्रे नमः। गुरुत्वं विस्तारं गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजात् क्षितिधरपतिः पार्वती निजात् नितम्बादाच्छिद्या नितम्बादाच्छिद्या त्वयि हरणरूपेण निदधे त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां गुरुरयमशेषां वसुमतीं नितम्बा प्राग्भारः नितम्बा प्राग्भारः स्थगयति लघुत्वं नयति च स्थगयति लघुत्वं नयति च गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजात् नितम्बादाच्छिद्य त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्बा प्राग्भारः स्थगयति लघुत्वं नयति च। ओम श्रीमात्रे नमः।